ॐ अस्य श्रीरामरक्षा स्तोत्रमन्त्रस्य बदुकशिखरे श्री सीतारामचन्द्रो देवतानुष्टुप् छन्दः सीताशक्तिः श्रीमान् हनुमान् कीलकं श्रीरामचन्द्र प्रत्यर्थे रामरक्षा स्तोत्र जपे विनियोगः। ओम श्री राम जय जय राम श्री राम जय राम श्री राम जय राम। ओम ध्याये दाजान बाहुन्द्र सरधनुषं बदमासनस्तंभितं वाशुशानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढ सीतामुखकमलमिल्लोचनं निर्दाभं नानालङ्कारदीप्तं दधत्मुरुजटामण्डलं रामचन्द्रं। ओम श्री राम जय राम श्री राम जय राम श्री राम जय राम श्री राम जय राम। ओम चरितं रघुनाथस्य शतकोटिं प्रविस्तरम् एकैकक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पल्लश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं शासितं धनुर्बाणं पाणिं दत्तं जरान्तकं स्वलीलया जगत्रार्तुमाविहृतमन्यं विभुं राम रक्षां पठेत् प्राज्ञ पापघ्निं सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजः कौसल्यौ दृशौ पातु विश्वामित्रः प्रियश्रुतिघ्राणं पातु मुखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्निष्कारमुखः करौ सीतापतिः पातु हृदयं जामदग्निजेतः मध्यं पातु खर्ध्वंसेनाभिं जाम्बवदाश्रयः सुग्रीवेशः गटी पातु शक्तिनिहन्मत्प्रभु उरु रघुत्तमः पातु रक्षकुलविनाशकृत जानुनिषेत्कृत पातु जङ्घे दशमुखान्तकः पादौ विभीषणश्रितः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृति पठेत स चिरायु सुखी पुत्री विजयै विनयै भवेत। पातालभूतलव्योम चारण छद्मचारणः न दृष्टमपि शक्तास्ति रक्षितं राम नाम भे रामेति राम भद्रेति रामचंद्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। ॐ जगज्जयत्रिमन्त्रेण राम नाम्नाभिरक्षितं यः कण्ठे धारे तस्य करस्थाः सर्वसिद्धय वज्रपञ्जनामेदं यो राम कवचं स्मरेत अव्यहताज्ञ सर्वत्र लभते जय मंगलम्। आदिष्ट्वान् यथा स्वप्ने राम रक्षामि मां हर तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदामपि रामस्त्रिलोकानां रामः श्रीमान् स नः प्रभुं तरुणरूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णजिनाम्बरौ फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातुरामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकुलनिहन्तारौ त्रायतां नो रघुत्तमौ आत्तसज्जधनुषा विश्वस्पृशा वक्ष्या सुग्निसङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणावग्रतपथि सदैव गच्छतां मम सन्नद्धः कवचिखङ्गी चापवाण्धरो युवा गच्छन् मनोर्थानश्च रामः पातु स लक्ष्मणः। रामो दाशरथी सुरो लक्ष्मणाञ्चरो बलि काकुत्स्थः पुरुषः पुरुणः कौसले रोहतमः वेदांग वेद्वेज्ञे स पुराण पुरुषोत्तम जानकी वल्लभ श्रीमान प्रमेय पराक्रमः इति तानि अपनित्यं मद्भक्त श्रद्धयान्वित स्वेधादिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्वादं श्यामं पद्माक्षं वेदवाससं स्तुवन्ति नामभिर्देवेन ते संसारिणो नराः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्री राम राम रघुनंदन राम राम श्री राम राम भक्ताग्रज राम राम श्री राम राम रणकर्कश राम राम श्री राम राम शरणं भव राम राम श्री रामचंद्र चरणौ मनसा स्मरामि श्री रामचंद्र चरणौ वशा गृह्णामि श्री रामचंद्र चरणौ शिरसा नमामि श्री रामचंद्र चरणौ शरणं प्रपद्ये। माता रामो मत्पिता रामचंद्र स्वामी रामो मत्सखा रामचंद्र सर्वस्वं मे रामचंद्रो दयालु नाथं जाने न जाने न जाने। ओम दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिराममरणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजं मारुतिर्वेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। ओम कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखं वन्दे वाल्मीकि कोकिलम्। ओम आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। भर्जनं भवबीजानां अर्जनं सुखसम्पदां तर्जनं यं दूतानां राम रामेति गर्जनं। रामो राजमणि सदा विजयते रामं रमेशं भजे। रामेणाभितानि सा चर्चमो रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं। रामे चित्लय सदा भवतु मे भो राम मामुद्धार। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने।